मदीयलक्ष्य लक्ष्य किन्नराम्बुराजि सुलक्षिणीरतीरधीरपत्यलक्ष्यपूजितं वसैत शैत्यपुष्पयाधकर्मम विकर्मदेतु दीयपादपङ्कजम्। हे नमामि देवि नर्मदे नमामि देवि देतु दीयपादपङ्कजम्। हरे सनत्कुमार नाचिकेत तत्रपादि तृतीयते सुमानसे सुनारदादि तत्पदे रविन्दुरन्ति देव ये कर्मराज्य सर्वदे तुदीयपादपङ्कजम्। हे नमामि देवि नर्मदे नमामि देवि भजे तुदीयपादपङ्कजम्। मदीय लक्ष्य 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 पाप लक्ष्य सारि सायुधं ततः सुजीव जन्तु तन्तु भुक्ति मुक्तिदायकं विरन्तु विष्णु शङ्करं तुदीय नाम वर्मदे तुदीयपाद। हे नमामि देवि नर्मदे नमामि देवि हे तुदीयपादपङ्कजम्। मदीयहोमृतं सुरं सुतं महेशकेशजातके किरातसूतवाणवेतु पण्डिते तटे नटे दुरन्तपापतापहार सर्वजन्तु सर्वदे।